ओमस्मद्गुरुभ्यो नमः। आदित्यान्तस्थितम् विष्णुम् शङ्खचक्रगदाधरम् दैत्यारिम् सुमनः सेव्यम् वन्दे धन्वन्तरिम् हरिम्। मध्नन्तम् क्षीरधम् देवैः वहन्तम् मन्दरम् गिरिम् आविर्भूतम् सुधावल्या वन्दे धन्वन्तरिम् हरिम्। किरीटतुलसीमाला कौस्तुभादिविभूषितम् पश्यन्तम् सस्मितम् देवान् वन्दे धन्वन्तरिम् हरिम्। पीयूषकलशीहस्तम् जलूकाविलसत्करम् नानौषधीपरिगतम् वन्दे धन्वन्तरिम् हरिम्। पीयूषहरणोद्युक्तान् दैत्यान् निर्जित्य तत्क्षणात् गोपायमानममृतम् वन्दे धन्वन्तरिम् हरिम्। मोहिनीरूपमास्थाय मोहयित्वादितेः सुतान् आशयन्तम् सुधाम् देवान् वन्दे धन्वन्तरिम् हरिम्। मायया देवपक्षस्थम् राहुम् विज्ञाय तच्छिरः निकृत्तवन्तम् चक्रेण वन्दे धन्वन्तरिम् हरिम्। आरोग्यम् दीर्घमायुष्यम् बलम् तेजो धियम् श्रियम् स्वभक्तेभ्योऽनुगृह्णन्तम् वन्दे धन्वन्तरिम् हरिम्। धन्वन्तरेरिदम् स्तोत्रम् भक्त्या नित्यम् पठन्ति ये अनारोग्यम् न तेषाम् स्यात् सुखम् जीवन्ति ते चिरम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगा सत्यम् सत्यम् वदाम्यहम्। ओमस्मद्गुरुभ्यो नमः।